दशमस्कन्धः अतेकषष्टितमोऽध्यायः 61st chapter रागं मध्यमावती। श्रीशुकोवाच एकैकशस्ता कृष्णस्य पुत्रा दशदशाबलाः अजीजनन्नवममान पितुः सर्वात्मसम्पदा गृहादनपगं वीक्ष्य राजपुत्र्योच्युतं स्थितं प्रेष्टं न्यमनसदस्वं स्वं न तत्त्वविदस्त्रियः चार्वब्जकोशवदनायत बाहुनेत्र सप्रेम हासरस वीक्षित वल्गुजल्पैः सम्मोहिता भगवतो न मनो विजेतुं स्वै विभ्रमी समशकन् वनिता विभूम्नः स्मायामलोकलवदर्शित भावहारी भ्रूमण्डल प्रहित सौरत मन्त्रशौण्डैः पत्यस्तु षोडश सहस्रमनङ्गबाणैः यस्येन्द्रियं विमदितुं करणैर्न शेकुः इत्थं रमापतिमवाप्य पतिं श्रियस्ता ब्रह्मादयोऽपि न विदुः पदवीं यदीयाम् वेजुर्मुदा विरतमेदितयानुरागहासावलोकनवसङ्गमलालसाध्यम् प्रत्युद्गमासन वरार्हण पाद सौचताम्बूल विश्रमण वीजन गन्धमाल्ये केश प्रसार शयन सपनोपहार्यैः दासी शता अपि विभोर्विददुस्पदास्यम् तासां यादशपुत्राणां कृष्णस्त्रीणां पुरोदिताः अष्टो महिष्यः तत्पुत्रान् प्रद्युम्नादीन् गृह्णामि ते चारुदेष्टः सुदेष्टश्च वीर्यवान् सुचारुः चारुगुप्तश्च भद्रचारुः तथा परः चारुचन्द्रो विचारुश्च चारुश्च दशमो हरेः प्रद्युम्न प्रमुखा जाता रुक्मिण्यां नावमाः पितुः भानुस्वर्भानुः प्रभानुः भानुमान् तथा चन्द्रभानुर्बृहद्भानुः अतिभानुः तथाष्टमः श्रीभानुः प्रतिभानुश्च सत्यभामात्मजा दश सामस्तुमित्रः पुरुजिते शतजित् सहस्रजित् विजयः चित्रकेतुश्च वसुमान्द्रविडक्रतुः जाम्बवत्या सुताकेते साम्बाद्या पितृसम्मताः वीरश्चन्द्रोश्वसेनश्च चित्रगुरुर्वेगवान् वृषः आमशङ्कुर्वसुः श्रीमान् कुन्तिः नाग्नचिते सुताः शुतः कविर्वृषो वीरः सुबाहुर्भद्र एकलः शान्तर्दश पूर्णमासः कालिन्द्या सोमको वरः प्रघोषो गात्रवान् सिंहो बलः प्रबल ऊर्ध्वगः माद्या पुत्र महाशक्तिः सह ओजो पराजितः वृको हर्षो निलो गृद्रो वर्धनोन्नाद एव च महाशपावनो वह्निः मित्रविन्दात्मजाक्षुतिः सङ्ग्रामजद्बृहत्सेनः शूरः प्रकरणोरिजित् जयः सुभद्रो भद्राया वाम आयुश्च सत्यकः दीप्तिमान् ताम्रतप्ताद्या रोहिण्याः तनया हरे प्रद्युम्ना च निरुद्धो भूत रुक्मवत्या महाबलः पुत्र्यां तु रुक्मिणो राजन् नाम्ना भोजकटे पुरे एतेषां पुत्रपौत्राश्च बभूवुः कोटिशो नृप मातरः कृष्णजातानां सहस्राणि च षोडश राजोवाच कथं रुक्मी हरिपुत्राय प्रादादुवितरं युधि कृष्णेन परिभूयस्तं हन्तुं रन्ध्रं प्रतीक्षते एतदाख्याहिने विद्वन् द्विषोः वैवाहिकं विदः अनागतं मतीतं च वर्तमानं मतीन्द्रियं विप्रकृष्टं व्यवहितं सम्यक् पश्यन्ति योगिनः श्रीशुकोवाच वृतस्वयंवरे साक्षात् अनङ्गः अङ्गयुतस्तया राज्ञस्तमेता निर्जित्य जहारैकरथो युधि यद्यपि अनुस्मरन् वैरं रुक्मी कृष्णावमानितः यतरद्भागिनेयाय सुतां कुर्वन् सुप्रियं रुक्मिण्याः तनयां राजन् कृतवर्मसुतो बली उपयेमे विशालाक्षीं कन्यां चारुमतीं किल दौहित्राय निरुद्धाय पौत्रीं रुक्मददाधरेः रोचनाबद्धवैरोपि स्वसुः प्रियचिकीर्षया जानन्नधर्मं तद्यौनं स्नेहपाशानुबन्धरः तस्मिन्नभ्युदये राजन् रुक्मिणी रामकेशवो पुरं भोजकटं जग्मुः साम्ब प्रद्युम्नकादयः तस्मिन् निवृत्त उद्भागे कालिङ्गः प्रमुखा नृपाः दत्तास्ते रुक्मिणं प्रोचुः बलं मक्षैः विनर्जय अनक्षज्ञो ह्ययं राजन् अपि तद्यसनं महत् इत्युक्तो बलमाहूय तेनाक्षैरुप्यदिव्यत शतं सहस्रमयुतं रामः तत्प्राददे पणम्
तन्तुरुप्यजयत्तत्र कालिङ्गः प्राह सद्बलं दन्तान् सन्दर्शयन् उच्चैः नामृश्यत् तद्हलायुधः ततो लक्षं रूप्य गृह्णात् ग्लहं तत्राजयद्बलः जितवानहमित्याह रुक्मी कैतवमाश्रितः मन्युना क्षुभितः श्रीमान् समुद्रैव पर्वणि जात्यानुनाक्षोऽतिरुषा निर्बुधं ग्लहमाददे तं चापि जितवान् रामः धर्मोणच्छलमाश्रितः रुक्मी निजं मया त्रेने वदन्तु प्राश्निका इति तदा ब्रवीण भोवानी बलेनैव जितोक्लगः धर्मदो वचनेनैव रुक्मी वदति वै मृषा तामनादृत्य वैदर्भो दुष्टराजन्यचोदितः सङ्कर्षणं परिहसन् बभाषे कालचोदितः नैवाक्षको विदायूयं गोपालावनगोचराः अक्षैः दीव्यन्ति राजानो बाणैश्च न भवादृशाः रुक्मिणैवम् अधिक्षिप्तो राजविश्च उपहासितः क्रुद्धः परिगमुद्यम्य जग्नेत रिम्न संसदि कलिङ्गराजं तरसा गृहीत्वा दशमोपदे दन्तानापतयत् क्रुद्धः यो अहसद्विवतैर्द्विजैः अन्ये निर्भिन्नबाहूर् शिरसोरुदिरोक्षिताय राजानो रुद्रुविर्भीता बलेन परिगार्दिताः निगते रुक्मिणीश्याले न अब्रवीत् साधु साधु वा रुक्मिणी बलयो राजन् स्नेहभङ्गभयादरिः ततो निरुद्धं सकसूर्ययावरं रथं समारोप्य कुशस्थलीं रामादयो भोजकटा दशार्हाः सिद्धा किलार्ता मधुसूदनाश्रया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्ध विवाहे रुक्मिवधो नाम एकषष्टितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।